नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः 13तमः श्लोकः अहमत्र पठामि। चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्। अतः श्लोकस्य पदच्छेदः चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्धि अकर्तारम् अव्ययम्। अनन्तरं श्लोकस्य अन्वयः गुणकर्मविभागशः चातुर्वर्ण्यं मया सृष्टं तस्य कर्तारमपि माम् अकर्तारम् अव्ययम् इति विद्धि। अन्ते श्लोकस्य सारांशश्च सत्त्वादिगुणानां तज्जन्यकर्मणां विभागमनुसृत्य ब्राह्मणक्षत्रियवैद्यशूद्र चतुर्वर्णत्वं मया सृष्टमस्ति। अस्य कर्तृत्वरूपेण अहमेव वर्ते, तथापि अहम् अकर्ता अव्ययश्च भवतीति त्वं विद्धि। धन्यवादः।